రెండు కలుపుకొని ముందుకు తీసుకొని నైవేద్యం చేసి ఇస్తాను. अनुरागाय नमः, बुद्धये नमः, अनगाय नमः, हरिवल्लभाय नमः, अशोक्ये नमः, अमृतये नमः, भोगभोगविनाशिन्ये नमः, भोग्यप्तये नमः, धर्मनिलये नमः, करुणाय नमः, योगमात्रे नमः, पद्मप्रिये नमः, पद्महस्तये नमः, पद्माक्षे नमः, पद्मसुन्दर्ये नमः, पद्मोद्भवाय नमः, पद्मिन्ये नमः, पद्मगन्धिन्ये नमः, पुण्यगन्धये नमः, शोभसन्नये नमः, प्रसादमुक्ते नमः, चन्द्रवरुणाय नमः, दिन्ये नमः, पुष्टये नमः, शिवाय नमः, विमलये नमः, शिवतत्त्वये नमः, सत्यये नमः, विश्वप्रिये नमः, भास्कर्ये नमः, गिरिवरये नमः, वराहर्ये नमः, यशस्विन्ये नमः, वसुन्धराय नमः, गुरुनाथाय नमः. ఈరోజు పూజ వాళ్ళు మాత్రం ఉండండి.